प्रथमचरणमतदानाय सर्वविधसज्जताः प्रवर्तमानाः। 17 एतस्मिन् चरणे सपाद 16 प्रत्याशिनां भाग्यनिर्धारणं जायेत। द्वितीय चरणाय प्रचारः तीव्रगत्या प्रवर्तमानः। केन्द्रीय गृहमन्त्री अमित शाहः तावत् अद्य गुजरात राज्यस्य गान्धीनगर अहमदाबाद इत्यनयोः नगरयोः प्रवासं कुर्यात्। तत्रैव भाजपाध्यक्षः जेपी नड्डा असम राज्यस्य कोकराझार इत्यत्र कुर्यात् जनसभाः। विपक्षिदलानामपि निर्वाचनप्रचारकार्यक्रमः द्रुततरः आलक्ष्यमाणः। कांग्रेस नेता राहुल गान्धी अद्य केरलस्य कन्नूर पलक्कड कोट्टायम जनपदेषु कुर्यात् निर्वाचनप्रचारम्। चतुर्थचरणस्य 96 आसनार्थम् अद्य अधिसूचना निर्गता स्यात्। आन्ध्रप्रदेशस्य सर्वेषु पादोन-200 अथ प्रथमचरणवर्तिषु 28 विधानसभासनेषु च अपि अधिसूचना प्रख्यापयिष्यते। IPL इति क्रिकेट् प्रतियोगितायाम् अद्य पंजाब किंग्स् इत्येतत् दलविरुद्धं मुम्बै इंडियन्स् इत्येतस्य दलस्य साम्मुख्यं जायेत। ध्यातव्यमस्ति यत् ह्यः क्रीडिते द्वन्द्वे दिल्ली कैपिटल्स् इत्येतेन दलेन गुजरात टाइटन्स् इत्येतत् दलविरुद्धं बृहत् जयः समर्जितः। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। लोकसभा निर्वाचनस्य प्रथमचरणगतमतदानाय निर्वाचनप्रचारः गतसायं स्थगितं गतः। प्रथमचरणीयं मतदानं तावत् एप्रिल मासिके 19 दिनाङ्के भविष्यति। एतस्मिन् हि प्रथमे चरणे 21 राज्यानां 2,100 लोकसभासनेभ्यः मतानि प्रदास्यन्ते। निर्वाचनायोगस्य मार्गनिर्देशानुसारं प्रथमे चरणे येषु आसनेषु मतदानं भविता तत्र निर्वाचनप्रचारः मतदानदिनाङ्कात् दिनद्वयात् पूर्वं समाप्तं भवति। अवधातव्यं यत् प्रथमे चरणे यत्र मतदानं संकल्पितमस्ति तत्र बिहार, उत्तरप्रदेश, मध्यप्रदेश, उत्तराखण्ड, पश्चिमबङ्गाल, छत्तीसगढ़ इत्येतानि राज्यानि सम्मिलितानि सन्ति। आहत्य प्रथमे चरणे 2,100 लोकसभासनेषु मतदानं भविष्यति। लोकसभा निर्वाचनाय प्रथमचरणगत निर्वाचनप्रचारस्य अनन्तरं द्वितीयचरणाय प्रचारः तीव्रगत्या प्रवर्तमानः अस्ति। केन्द्रीय गृहमन्त्री अमित शाहः तावत् अद्य गुजरात राज्यस्य प्रवासं कुर्यात्। तत्र गान्धीनगरे प्रातः आरभ्य सायं यावत् अमित शाहः नैर्वाचनिकीं मार्गप्रचारयात्रां कुर्यात्। अमित शाहः स्वीय निर्वाचनकार्यक्रमस्य आरम्भं प्रातः 9 वादने अहमदाबाद नगरस्य APMC सर्कल इत्यतः साणन्दस्थिते नलसरोवर चतुष्फथं यावत् प्रचारयात्रां कृत्वा करिष्यति। एतस्याः प्रचारयात्रायाः अनन्तरं सपाद 10 वादने असौ गान्धीनगरस्थे JP गेट इत्यतः टावर चौक कलोल इति स्थलं यावत् मार्गप्रचारयात्रां करिष्यति। सायं 4 वादने असौ अहमदाबाद नगरस्य सरदार पटेल चौक इत्यतः KK नगरं यावत् अथ वलीनाथ चौक इत्यतः जीवनराज पार्क 4 रास्ता पर्यन्तं प्रचारयात्रां करिष्यति। रात्रौ 8 वादने च अहमदाबाद नगरस्थे बेजलपुरे प्रचारयात्रायाः अनन्तरम् एकां नैर्वाचनिकीं जनसभां सम्बोधयिष्यति अमित शाहः। असौ गान्धीनगर लोकसभासनात् वर्तमानसांसदः अस्ति अथ ऐषमः अपि एतस्मात् एव आसनात् असौ प्रत्याशी अस्ति। उत्तरप्रदेशे श्वः अर्थात् एप्रिल मासस्य 19 दिनाङ्के 8 आसनेषु प्रथमचरणात्मकं मतदानम् अनुष्ठास्यते। एतस्मिन् प्रथमे चरणे आहत्य 43 लक्षाधिकैककोटि मतदातारः स्वीयं मताधिकारं प्रयोक्ष्यन्ति। एतेषु 23 सहस्राधिक 670 लक्षं पुरुषमतदातारः अथ 14 सहस्राधिक 67 लक्षं महिला मतदातारः सम्मिलिताः सन्ति। अत्र क्रमे तावत् 24,800 किन्नर मतदातारः अपि सन्ति।
अवधेयं यत् लोकसभानिर्वाचनस्य प्रथमचरणाय 93,600 मतदानकेन्द्राणि अथ 2,40,814 मतदानस्थलानि स्थापितानि सन्ति। लोकसभानिर्वाचनस्य चतुर्थचरणाय अद्य अधिसूचना प्रकाशयिष्यते। एतस्मिन् चरणे 9 राज्येषु अथ एकस्मिन् केन्द्रशासिते प्रदेशे स्थितेषु 96 आसनेषु मे मासस्य 13 दिनाङ्के मतदानं भविष्यति। चतुर्थे चरणे तावत् आन्ध्रप्रदेशस्य सर्वेषु 25 आसनेषु, तेलङ्गानाराज्यस्य 17 आसनेषु, एवमेव उत्तरप्रदेशस्य, महाराष्ट्रराज्यस्य, मध्यप्रदेश, पश्चिमबङ्गालानां, बिहारराज्यस्य, झारखण्ड-ओडिशाराज्ययोः अथ जम्मूकश्मीरे च पृथक् पृथक् संख्यासमन्वितेषु आसनेषु मतदानानि अनुष्ठास्यन्ते। तत्रैव लोकसभानिर्वाचनस्य तृतीयचरणाय नामाङ्कनपत्रप्रपूरणं श्वः समाप्तं स्यात्। तावतेतस्मिन् तृतीये चरणे 10 राज्यानाम् अथ केन्द्रशासितप्रदेशद्वयस्य 94 आसनेभ्यः मे मासस्य 7 दिनाङ्के मतदानानि आयोजयिष्यन्ते। एतेन सममेव आन्ध्रप्रदेशस्य विधानसभार्थम् अथ ओडिशा विधानसभार्थं प्रथमचरणस्य मतदानाय अपि अद्यैव अधिसूचना प्रकाशयिष्यते। ध्येयं यत् आन्ध्रप्रदेशे एकस्मिन्नेव चरणे विधानसभानिर्वाचनानि भविष्यन्ति। श्वस्तनलोकसभानिर्वाचनस्य प्रथमचरणगतमतदानार्थं सन्नद्धता प्रायः पूर्णतां प्रति आयाता। एतदर्थं मतदानकेन्द्रेषु ईवीएम इति मतदानाङ्कनयन्त्राणि प्रेष्यमाणानि सन्ति। मेघालयस्य तुरा लोकसभाक्षेत्रस्य विभिन्नेषु मतदानकेन्द्रेषु ईवीएम इति मतदानाङ्कनयन्त्राणि प्रेष्यन्ते। मेघालयस्य तुरा शिलाङ्गयोः लोकसभासनयोः मतदानं प्रथमचरणस्य मतदानं श्वः अर्थात् एप्रिल मासस्य 28 दिनाङ्के एव जायेत इति। आज ही हमारा P-2 डे का मेजर जो चंक ऑफ हमारे पोलिंग पार्टीज रहेंगी वो स्टार्ट करेंगे यहाँ से मूवमेंट करना। तो आज सुबह 5:30 बजे से मूवमेंट चालू है हमारा। सब लोगों ने अपने अपने मटेरियल कलेक्ट किए हैं, ईवीएम्स कलेक्ट किए हैं और वो करते करते साथ में जो हमारा ग्रीन इस बार इलेक्शन का जो ईसीआई का मैंडेट है उसके दौरान हम लोग 2 पौधे पहले वोटर, जो मेल वोटर और जो फीमेल वोटर हैं उनके लिए भी दे रहे हैं, वो भी कलेक्ट कर रहे हैं। साथ ही साथ जो इन्फॉर्मेशन स्लिप्स वगैरह रहती हैं, VIS रहते हैं, BLOs के लिए काम जो रहता है, वो सारी चीज़ों का आज मूवमेंट चालू हुआ है। लोकसभानिर्वाचनार्थं मणिपुरराज्ये तावत् श्वः अथ एतस्यैव मासस्य 26 दिनाङ्के च मतदानम् अनुष्ठास्यते। प्रशासनेन एतदालक्ष्य कठोरसुरक्षाव्यवस्था कृता अस्ति। शान्तिपूर्णमतदानं सुनिश्चेतुं सुरक्षाबलानि बृहत्संख्यायां तत्र नियोजितानि सन्ति। Extensive exercise has already been done by the concerned teams, so we don't foresee any such major challenge as such. However, election poll day, we never know and if any law and order situation may arise or not, so preparedness for that has also been kept in place, so we don't foresee any such major challenge as such. So even if any situation arises, our team is fully ready to ensure smooth conduct as well as to ensure fair and transparent election process. तेलंगाना राज्यस्य हैदराबाद लोकसभासनात् भारतीय जनता पार्टी इत्येतस्य दलस्य प्रत्याशिनी माधवी लता इत्यसौ रामनवमी शोभायात्रार्थम् अनुमतिः कथं न प्राप्ता इति विषयमालक्ष्य राज्यप्रशासनं धर्मनीतिगतभेदभावार्थं प्रहृतवती। असौ उक्तवती यत् रमजान इत्यस्य समये यदि कश्चन अपि प्रतिबन्धः न स्थापितः तर्हि रामनवमी शोभायात्राम् उद्दिश्य किमर्थं प्रतिबन्धः कृतः इति। अगर ये रूल फॉलो करते हैं, दोनों कौम के लिए एक ही रूल फॉलो करना, लेकिन रमजान में वो अलग रूल फॉलो कर रहे हैं और जब तक श्री रामनवमी आया अलग रूल फॉलो कर रहे हैं। आप क्या हमारे हिंदुओं का ये हक नहीं बनता? अरे यार तब क्या करना, जब आता है इलेक्शन तब आता, ये त्योहार मनाना बंद कर ले। अब बंद करना है तब रमजान पे बंद करना था, सिर्फ श्री रामनवमी को क्यों बंद कर रहे हैं आप?
केन्द्रीय मंत्री अथ भाजपा इत्येतस्य दलस्य वरिष्ठ नेता अनुराग सिंह ठाकुरः स्वनिर्वाचनप्रचारक्रमे हिमाचलप्रदेशस्य ऊना स्थिते मातृचिन्तपूर्णिमन्दिरे पूजनम् अनुष्ठितवान्। ततः पश्चात् वार्ताहरैः सह संवादक्रमे असौ अवदत् यत् कांग्रेस दलं स्वगृहम् एव परिपालयितुं न समर्थं, परम् अन्येषु दोषारोपणं तु सततं करोति इति धिक्। भारतीय जनता पार्टी देश में 400 सीट की लड़ाई लड़ रही है, कांग्रेस 40 के लिए संघर्ष कर रही है। पूर्ण बहुमत की सरकार 2014-19 में भी देश की जनता ने बनाई, 24 में बनाने के लिए तैयार है। 2014-19 में भी चारों की चारों सीटें हिमाचल ने जिताई, 24 में भी भारतीय जनता पार्टी को जिताने के लिए तैयार है। जहां तक कांग्रेस की बात है, अगर वो अपने विधायकों को नहीं संभाल पाए, उनके काम नहीं करवा पाए, क्षेत्र का विकास नहीं करवा पाए, जो वायदे किए थे वो पूरे नहीं कर पाए, अपना घर न संभाल पाए और दूसरों पर ठीकरा फोड़े, ये कहीं से उचित नहीं है। लोकसभा निर्वाचनम् आलक्ष्य कांग्रेस दलस्य नेता राहुल गान्धी अद्य केरलराज्ये प्रचारं समाचरेत्। केरलराज्यस्य कन्नूर, पलक्कड, कोट्टायम इत्यत्र अनुक्रमं 3 स्थलेषु सः निर्वाचनप्रचारं कुर्यात्। अत्रान्तरे प्रथमं तावत् राहुल गान्धी मध्याह्ने 12 वादने केरलराज्यस्य कन्नूरस्थले, ततः च प्रायः 1 वादने पलक्कडस्थले जनसभां सम्बोधयिष्यति। तत्रैव मध्याह्नानन्तरं सः कोट्टायम स्थले निर्वाचनपरां जनसभां सम्बोधयिष्यति। कांग्रेस दलीयः नेता राहुल गान्धी ह्यः एकस्मिन्नेव क्रमे भारतात् दरिद्रतोन्मूलनपरात् स्वप्रतिज्ञावचनात् पृष्ठे गतः इव प्रतीतः। राजस्थानस्य अनूपगढ़नगरे जनसभायाः क्रमे स्वदलीयनिर्वाचनघोषणापत्रे विहितानि प्रतिज्ञावचनानि यदा तेन ख्यापितानि आसन्, तदा तत्पक्षतः निगदितमासीत् यत् दरिद्रताग्रस्तपरिवारं प्रत्येकमहिलार्थम् 1 लक्षरूप्यकाणां प्रापणबलेन देशात् दारिद्र्यस्य निवारणं करिष्यते इति। परन्तु ह्यः गाजियाबादनगरे सपा इत्येतस्य दलस्य अध्यक्षेण अखिलेश यादवेन सह अनुष्ठिते वार्ताहरसम्मेलनस्य समये राहुल गान्धी एकस्मिन्नेव क्रमे देशात् दरिद्रतोन्मूलनात् स्वप्रतिज्ञावचनतः पृष्ठे गतः इव प्रतीतः। तेन उक्तं यत् दारिद्र्यता गभीरः प्रहारः एव कर्तुं शक्यते इति। ह्यः रामनवमी पर्वावसरे अयोध्यायाः राममन्दिरे भगवतः श्रीरामस्य अद्भुतरीत्या सूर्यतिलकः जातः। ह्यः द्विप्रहरे 12 वादनात् परं 5 निमेषावधिकः सूर्याभिषेकः अभवत्। यदा भगवतः श्रीरामस्य बालविग्रहे नाम तदीये शिरसि सूर्यकिरणाः आपतिताः, तदा समग्रं दृश्यम् अलौकिकं दिव्यं च अजायत। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।